वंदे संस्कृतमातरम्। स्वस्ति श्री शुभकृत्नाम संवत्सरस्य माघ शुक्ल अष्टम्याः आदिवासरस्य तदनु त्रयोविंशत्युत्तर द्विसहस्रतम वर्षस्य जनवरी नवविंशतितम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका साई सरस्वती, वार्ता संपादकः सामल मोहनः। अद्यतन वार्ताः। हॉकी प्रपंच कप क्रीडा स्पर्धासु भारतस्य क्रीडागणः ह्यः साउथ अफ्रीका क्रीडागणेन सह क्रीडित्वा पंच अंकान् साधयित्वा विजयं साधितवान् आसीत्। भारतस्य प्रधानी श्रीमान् नरेन्द्र मोदी महोदयः ह्यः देहल्यां संचालितेषु एनसीसी वार्षिकोत्सवेषु मुख्यातिथिरूपेण भागं गृहीत्वा भाषणं कुर्वन् अस्माकं देशाय समयः आगतः, प्रपञ्चः एव भारतं पश्यति, भारतस्य अभिवृद्धये युवशक्तिः एव कारणीभूता अस्ति, युवशक्तिः एव भारतं अग्रे प्रवर्तयति इत्येवं संसूच्य तदनन्तरं पञ्चसप्ततिरूप्यकाणां नाणकमेकम् आविष्कृतवान् आसीत्। अयोध्या रामजन्मभूमि गर्भालये संस्थाप्यमानं श्रीरामस्य विग्रहं नेपाल देशे लभ्यमानाभ्यः षट्कोटिवर्षाणां पुरातनीभ्यः सालग्रामशिलाभ्यः निर्मातुं श्रीरामजन्मभूमि तीर्थक्षेत्रट्रस्ट् संस्था ह्यः निर्णयं स्वीकृतवती। भारते चीतकानां संख्याम् अभिवर्धयितुं केन्द्रसर्वकारः विशेषरूपेण प्रयत्नं करोति। अस्मिन् विषये केन्द्रसर्वकारः गत सेप्टेम्बर् मासस्य सप्तदशे दिनाङ्के नमीबियातः अष्टचीतकान् आनीतवान्, तथैव अग्रे शताधिकचीतकान् भारतं प्रति आनेतुं दक्षिणाफ्रिकादेशेन सह ह्यः सन्धिं कृतवान् इति। आन्ध्रप्रदेशस्य तिरुमलक्षेत्रे टीटीडी संस्था ह्यः रथसप्तमी उत्सवान् वैभवेन संचालितवती। अस्मिन् अवसरे श्रीदेवी भूदेवी समेत श्रीमलयप्पस्वामी प्रातः सूर्यप्रभावाहने रात्रौ चन्द्रप्रभावाहने च भक्तेभ्यः दर्शनं दत्तवान्। तेलंगाणायाः संस्कृतभारती महदेपुरपट्टणस्य ब्रह्मविद्याकुटीरे संचालितस्य सप्तदिवसीयस्य संस्कृतभाषाप्रबोधनवर्गस्य समारोहकार्यक्रमं ह्यः वैभवेन संचालितवती। अस्मिन् समारोहकार्यक्रमे मुख्यातिथिरूपेण प्रान्तसहकार्यदर्शी प्राचार्यः नरसिंहाराव महोदयः प्रधानवक्तृरूपेण संस्कृतभारत्याः दक्षिणमध्यक्षेत्रसङ्घटनामन्त्री श्रीमान् नागराजभट्ट महोदयः च भागं गृहीत्वा शिक्षार्थीन् उद्बोधितवन्तौ इति वार्ताः। अद्यतनं सुभाषितम्। स्थानभ्रष्टाः न शोभन्ते, दन्ताः केशा नखा नराः, इति विज्ञाय मतिमान् स्वस्थानं न परित्यजेत्। भावः: मुखस्य दन्ताः, शिरसः केशाः, अङ्गुलीनां नखाः, मनुष्याः च स्वस्थानं त्यक्त्वा पर्यटन्ति चेत् सुशोभिताः न भवन्ति, अतः बुद्धिमन्तः एतद्विज्ञाय स्वस्थानं कदापि न त्यजन्ति इति।